सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कदाचित् डाक्टर् राजेन्द्रप्रसादस्य गान्धीवर्यस्य च मेलनं जातं। गान्धीवर्येण दक्षिणाफ्रिकायां यत् कृतं तत् जानाति स्म राजेन्द्रप्रसादवर्यः। अतः गान्धीविषये विशेषाभिमानः आसीत् तस्य। चम्पारणीयकृषिकाणां विषये राजेन्द्रप्रसादः शुल्कम् अस्वीकृत्य न्यायालये वादं करोति इति विषयः गान्धिना ज्ञातः आसीत्। राजेन्द्रप्रसादम् अभिनन्दन् गान्धिः अवदत्, आर्य, भवान् चम्पारणकृषिकाणां व्यवहारे शुल्कं विना न्यायालये वादं करोति यत् तत् नितरां समुचितं। चम्पारणीयाः कृषिकाः सर्वथा निर्धनाः। आङ्ग्लसर्वकारः तेषां विषये दुराचारं करोति। एतत् विरुद्ध्य न्यायालयं गन्तुं चम्पारणीयानां समीपे धनं नास्ति। अस्मद्भ्रातॄणां विषये जायमानं दुराचारं दृष्ट्वापि कथं मौनेन स्थातुं शक्येत? अतः मया न्यायालये अभियोगः कृतः। चम्पारणीयानां विषये तु अहं कार्यं करोमि, किन्तु समग्रे देशे एव जनाः दुराचारविषयतां गताः सन्ति। तेषां विषये कः सङ्घर्षं कुर्यात् इति चिन्ता मम। राजेन्द्रप्रसादः सविषादम् अवदत्। क्षणं विचिन्त्य गान्धिः अपृच्छत्, यदि अहम् एतस्मिन् क्षेत्रे कार्यं कुर्यां तर्हि भवतः साहाय्यं प्राप्यते किम् इति। मम एकस्य एव किं, समग्रस्य देशस्य एव साहाय्यं प्राप्येत। देशस्य स्वातन्त्र्यं स्यात् इति देशस्थः एकैकः अपि जनः इच्छति, किन्तु नेतृत्वं न केनापि ऊढम् इत्यतः देशव्यापी सङ्घर्षः न प्रवर्तते। दूरदृष्टिमान् कोऽपि नेतृत्वं यदि वहेत् तर्हि समग्रः अपि देशः एव स्वातन्त्र्यसङ्ग्रामे अवश्यमेव भागं गृह्णीयात्। नेतृत्वहीनता एव इदानीं देशस्य समस्या। भवादृशानां सहकारः यदि भवेत् तर्हि नेतृत्वम् अहम् अवश्यमेव वोढुम् अर्हेयम् इति गान्धिना उक्तं। साधु, नेतृत्ववहनकार्यम् आरभ्यताम्। तदा भवता सर्वतः अपि सहकारः अवश्यमेव प्राप्यते इति राजेन्द्रप्रसादः उक्तवान्। एतस्य सम्भाषणस्य परिणामतः एव गान्धीवर्यः स्वातन्त्र्यसङ्ग्रामस्य नेतृत्वम् अवहत्। जनसहकारः तेन विशेषतः प्राप्तः। तस्य फलरूपेण एव 1749-1900 वर्षे भारतेन स्वातन्त्र्यं प्राप्तम्।